रैक रैक बना हुआ है ना। हाँ जी, मेरा मोबाइल भी ले आना। ओए में बैठा है। करते अनाज पैदा इंसान यज्ञ से, क्योंकि जल्दी प्रसन्न होते हैं भगवान यज्ञ से। इस बात को केंद्र में रख करके यज्ञ परंपरा प्रारंभ हो रही है। ध्यान दीजिएगा, प्रेम से किया हुआ हर यज्ञ हर यज्ञ होता है। अगर आप प्रेम से एक समिधा भी, एक आहुति भी डालते हैं तो वो हरि स्वीकार करते हैं। प्रेम से किया गया संपूर्ण यज्ञ जनमानस के हित में, विश्व कल्याण के हित में होता है। इसलिए आप सबसे मैं निवेदन करूंगा, हरिवंश प्रेम यज्ञ में जरूर आइएगा, यज्ञ में आहुति दीजिएगा, पूर्णाहुति में सहयोग दीजिएगा एवं तुलसी वर्षा में भगवान के ऊपर तुलसी की वर्षा करके अपना जीवन धन्य कीजिएगा। आप सब बड़े सौभागी हैं जो आप सबको हरिवंश पुराण के ऊपर में तुलसी की वर्षा करने का सौभाग्य प्राप्त हो रहा है। ओम नमो भगवते वासुदेवाय इस मंत्र का जाप होगा। इस मंत्र के साथ में अगर आप एक भी तुलसी के पत्र भगवान के ऊपर डालते हैं तो आपको करोड़ यज्ञ करने का पुण्य मिलता है। ऐसे सुअवसर से न चूकिएगा। इसलिए आप सबसे मैं निवेदन कर रहा, अविलंब अधिक से अधिक संख्या पर सम्मिलित होकर के तुलसी वर्षा को, यज्ञ को परिपूर्ण कीजिएगा। इसी श्रद्धा और भाव के साथ जय श्री राधे, जय श्री कृष्ण। वो जो बैठे रहा ना कुर्सी में है, वो जो बैठा। पूजा रूम के बगल में जाओ, टेबल अभी आप लोग तुलसी पत्र डाल रहे हैं, जब हवन हुआ तो तुम चले जाना। प्रमुख यजमान ऊपर में है। हाँ, पुस्तक में क्या हो भैया? पुस्तक में क्या हो? चावल को कर दो ना। टेंट वाले भैया, टेंट वाले भैया, आप जहाँ कहीं भी हैं, आपसे निवेदन है, अविलंब भागवत के मंच पर आएंगे। सम्माननीय करण भैया, आपसे निवेदन है, आप जहाँ कहीं भी होंगे अविलंब भागवत के पंडाल पर आएंगे। टाइम लागी, टाइम लागी, ये शूटिंग में है। गोल गोल बना के बैठा है ना। हाँ, काका नंबर है। हाँ, तो एक पत्री रख ले, वो गोल बना बना के कौन है? चार चार दिन बैठ जाओ। पत्ता पत्ता। ध्यान दीजिएगा परिवारगण, यजमान के परिवारगण जो लोग नीचे में हैं उनसे मैं निवेदन करूंगा, तुलसी वर्षा प्रारंभ हो रही है, आप सभी तुलसी वर्षा के लिए ऊपर आइएगा। तुलसी वर्षा के पश्चात हवन होगा, हवन के पश्चात पूर्णाहुति होगी और पूर्णाहुति के पश्चात सहस्त्रधारा स्नान करा करके आप सबको महाप्रसादी स्वरूप भंडारे में भोजन की व्यवस्था की गई है, भोजन ग्रहण करेंगे। तत्पश्चात यह सप्त दिवसीय सत्संग पूर्ण विराम को जाएगी। इसलिए नगरवासियों से, क्षेत्रवासियों से, अंचलवासियों से, परिवारगण से निवेदन है कि आप सभी यज्ञ में आकर के यज्ञ को परिपूर्ण कीजिएगा। तुलसी वर्षा प्रारंभ हो रही है, आप सभी ध्यान दीजिएगा। एक महामंत्र का जाप होगा, ओम नमो भगवते वासुदेवाय नमः। इस मंत्र का जाप करते करते आप सबको तुलसी की वर्षा अपने सामने रखे हुए पात्र पे करनी है। अगर तुलसी का पत्र खत्म हो जाता है तो उसको उठा करके पुनः आप तुलसी वर्षा कर सकते हैं, क्योंकि तुलसी का पत्र, बेल का पत्र, ये सभी 6 माह तक बासी नहीं होते, इसलिए आप सब इनका पुनः उपयोग कर सकते हैं। साथ में ध्यान दीजिएगा। Papa. 14 महीना छोटे बड़े। छोटे कर देंगे, बड़े बड़े कर देंगे। छोटे कर हरिओम हरिओम। बोले गिरिराज भगवान की जय, वृंदावन बिहारी लाल की जय, बांके बिहारी सरकार की जय, श्रीमद् भागवत महापुराण की, श्री हरिवंश महापुराण की, सर्वाभय विराजित देवी देवता की, अपने अपने माता पिता की, अपने अपने सदगुरुदेव की। बोले गिरिराज भगवान की जय। हरि ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणत क्लेशनाशाय गोविंदाय नमो नमः। यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते। नमस्तस्मै विष्णवे विष्णवे नमः। समस्तभूतानामादिभूताय विकृते अनेक रूप रूपाय विष्णवे प्रभु विष्णवे। श्रुत्वा धर्मान् पावनानि च सर्वश युधिष्ठिरा पुनरेवाभवभासदः। किमेकं देवतं लोके किमप्येन परायणम् स्तुवन्तं किं च प्राप्नुयात् वा सुमम्। को धर्म सर्वधर्माणां भवतः परमो मतः। ये जममुच्यते जन्तुर्जन्म संसार बन्धनात् जगत्प्रभो देवदेवं पुरुषोत्तमम्। स्तुवन्नाम सहस्रेण पुरुष सततो स्थितः तमेव चार्चन्त्यं भक्तया पुरुषोत्तमम्। ध्यायत्यं यजमानस्यैव च अनादिनिधनो देव विष्णु सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखागितो भवेत्। ब्रह्मण्यं सर्वयज्ञं च लोकानां कीर्तिवर्धनं लोकनाथं अद्भुतं सर्वभूतभोगवम्। एष मे सर्वधर्माणां धर्मोऽधिकमत। भक्तवक्ता पुण्डरीकाक्ष स्तवैरंगे सदा। परमं यो महत्तेज परमं यो महत्तप परमं यो महद्ब्रह्म परमं य परायण। पवित्राणां पवित्रं यो मङ्गलां च मङ्गलं दैवतं देवतानां च भूतानां यो पिता। यतः सर्वाणि भूतानि भवतानि जगागमे यस्मिन् च प्रलयं च यान्ति पुनरेव यन्ति। तस्यं लोकप्रधानस्य जगन्नाथस्य भूपते विष्णूनां सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौराणि विख्यातानि महात्मतः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वा विश्वमस्कारो भूतभव्य भूतप्रभो भूतगेत भूतभावो भूतात्मा भूतभावना भूतात्मा परमात्मा च मुक्तानां परमं गतिम्। अभिभव पुरुषः साक्षी क्षेत्रयोगेश्वरैव च योगो योगविद्यां वेदां प्रधान पुरुषेश्वर। नारसेव वपु श्रीमान् केशव पुरुषोत्तम सर्व सर्व शिवास्थाणो भूतादिनैवभ्य। संभवो भवतो भर्ता प्रभव प्रभु ईश्वर स्वयंभू शंभुरादित्य पुष्कराक्षो महास्वन। अनादि निधनो दाता विधाता धातुरुत्तम अप्रेम्यो हृषिकेश पद्मनाभो अमर प्रभु। विश्वकर्मा मनुस्त्रष्टा स्थाविष्करो ध्रुव अग्राह शाश्वता कृष्ण लोहिताक्ष प्रदर्शन। प्रबोध स्त्री कुंकाम्ब पवित्र मंगलम परम। ईशाना प्राणदा प्राणो ज्येष्ठ श्रेष्ठ प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदन। ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रम अनुत्तमो दुराधर्ष कृतिका कृत्यात्मान। सुरेशा तृणं सर्व विस्फुरेत प्रजाभव। अहं संवत्सरो व्याल पत्य सर्वदर्शन अज सर्वेश्वर सिद्धि सिद्धि सरारिकृत। विशाखपि आत्मा सर्वयोगी स्मृत। वर्षव सोना सत्य समात्मा सम अमोघ पुंडरीकाक्षो विश्वकर्मा विशाकृति। रुद्रो भवसे राम ब्रूह विस्मयोनि सुचिस्रवा अमृत शाश्वत स्थारुण वराहो। तम सर्वगा सर्वविद्वानो शिक्षणो जनार्दन वेदो वेद विद्यांगो वेदांगो वेदविद्कवि लोकाध्यक्ष सराध्यक्षो धर्माध्यक्ष कृताकृति चतुरात्मा चतुर्व्यूह चतुर्वश चतुर्भुज प्राजनभोजन मुक्ता सहस्रो गागिज अनुभो भृगो चेताः विष्णुयोनि पुनर्वसु उपेन्द्रो वामना प्रांशुर मोघ सुचरितः अनिन्द्र संग्रह सर्वो धृतात्मा नियमो यमा। विद्यो वेद्य सदा योगी वीरः माधवो अनिन्द्रो महामाधो महोत्साहो महाबल महाबुद्धिर महावीरो महाशक्ति महाद्युति अनिन्द्र श्री आत्मा मानवे महाकृत महेश्वासो महीभद्र श्रीवास सदामते अनिरुद्ध सुरानंद गोविंद गोदापति मरीचि धर्मनो हंस सुपर्णो भुजगोत्तम हिरण्यनाभ सुतपाः पद्मनाभो प्रजापति अमृत्यु सर्वदिक्श्रीः संदाता सन्निवानस्त्र अजो दुर्मसो शास्त्र च विस्तृतात्मा सुरारिः गुरुर्गुरुर्तमो धाम सत्य सत्य पराक्रम निमसो अग्निसेवः स्निग्धि वाचस्पतिधारण अग्रणी ग्रामीण श्रीमान योननेता समीरण सहस्रमूर्ता विश्वात्मा सहस्राक्ष सहस्रपाद आवर्तनो निवृत्तात्मा समृत समृतदर्शन अहसवत्करो बहिः हरिरणीलो धरणीधर सुप्रसाद प्रसन्नात्मा विश्वदृक् स्वगुरो सत्कर्ता सत्कृति साधुर नारायणो नरा असंख्य प्रेयात्मा विशिष्टा सृष्टि रुचि सिद्धार्थ सिद्ध संकल्प सिद्ध सिद्ध साधना वृषाहि वृषभो विष्णु बृहस्पर्वा विशोधर वर्धनो वर्धमानश्च विविक्त सुधिसागर सुभजोदुद्रो वामीह महेन्द्रो सुभोवसु नयग्रूपो मोदरूप स्थितिविष्ट प्रकाशन ओजस्तेजो बुद्धिधर प्रकाशन प्रपात्म सिद्धेश्वरो मंत्रश्च चंद्रादुति अमृते संभवो भानो सस्मिन्दो सुरेश्वर औषधं जगतं सेतु सत्यधर्म पराक्रम गोधव भूमपन्नाथ पवन पवन कामः कामकृत्कान्त कामं काम प्रदापो युगादेव नामो महाशय अदृश्यो व्यक्तरूपश्च सहस्रदिग् इष्टो विशिष्टशिष्टश्च शिखण्डिनो सोमस क्रोहा क्रोधकृताकृत विष्णुबाहुर्मेधर अच्युत प्रतिता प्राण प्राणदो वासमानुज अपानिरेन्द्रियतात्मा अमन्त्रद प्रसिद्ध स्कंद स्कंदरो धर्मो वरदो वायो वाहन वासुदेवो महाद्भुत आदिरेव पुरंदर अशोकस्तन्तारस्य सूरसौर्यजनेश्वर अनुकूल सदावर्त पद्मी पद्मनिवेक्षण पद्मनाभो अरुन्दाक्ष पद्मगर्भ शरीरभृत मयूरमिल्वो वृद्धतात्मा महतो गरुडध्वज अतुल सर्वो भीम सम्यज्ञो हरिर्हरि सर्वलक्षण्यो लक्षण्यो लक्ष्मीवान् विक्षरो रोहितो मार्गो हेतु धर्मोत्तरस महीधरो महाभागो वेगवान् अमितासन उद्भव चौघ देव श्रीगर्भ परमेश्वर करणं कारणं कर्ता विकर्ता गहनो गृह व्यवसायो व्यवस्थान संस्थान संस्थो ध्रुव परद्धि परम सृष्टु पुष्ट सुभीक्षण रामो विरमो विरजो मार्गो नेवो नेवो ने वीन शक्तिमता श्रेष्ठो धर्मो धर्म उत्तम वैकुंठ पुरुष प्राण प्राणदा प्राणप्रदो हिरण्यगर्भो शत्रुघ्नो व्याप्तो व्याहो हृदय काला परमेष्टो परिग्रह उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणा विस्तार स्तवारताडो प्रमाणं अनर्थो नर्को महाकोशो महाभोगो महाधन अनिमेण स्थानिष्टोस घोरमलभ्यो महाकन नक्षत्र नेमि नक्षत्रे क्षम क्षाम समीहन यज्ञो यज्ञो मह्यज्ञ कीर्तो सत्र सदांगति सर्वदर्शे भोक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुब्रत सुमुख सूक्ष्म सुवोस सुखद सुहृद मनोहरो जित क्रोधो वीरबाहो विदारण स्वपान समो व्यापी नैकात्मा नैककर्मकृत वत्सलो वत्सलो वत्सी रत्नकर बोधनेश्वर धर्म गुरुमतमकृतीय सदस्य अभिज्ञाता सहस्रातो विधाता कृतक्षण गर्भरे गवस्ति नेमि समतंग सिंहो भूत महेश्वर आदिदेवो महादेवो देवेशो देवगुरु उत्तरो गोपतिर्गुप्ता ज्ञानमति पुरातन शरीर भूत भोक्ताः कपीन्द्रो भूरि दक्षिण सोम कोम सोम पुरदिक्षमः विनियोजय सहस्रक्षो सहस्राक्ष सात्वां जीवो विनीता साक्षी मुकुन्दो अमित विक्रम अम्बो नीरदितात्मा महोदक्षिणकृत अजो महाकरु सुभावायो जितामेन्द्र प्रमोदन आनंदो नंदनो नंद सत्यधर्म त्रिविक्रम महर्षि कपिलाचार्य कृतज्ञो वेदनीपति त्रिपदक्षी दशादक्षो महाशृंग कृतांकृत। महावराहो गोविंद सुपेण कनकागते गुम्भो कपिलो गनोह गुप्तज चक्रराज वेदास्वात्मविद कृष्णो कृष्णो तंगरुच्युत वरुणो वारुणो कृष्ण विस्करं यो महात्मन भगवान भगवानंदी वनमाली हलायद आदित्य ज्योतिरादित्य सहिष्णु उत्तम सुधन्वा कंड परशुह दानवो दिव्य शरद्यासु वाचस्पति योनिज त्रिसामा सांग सामा निर्वाण भेषजं संन्यास गक्षम शान्तो निष्ठा शान्ति परायणं शुभांगा शान्तिरादिष्ट कुमद कोलिशै गोहितो गोपति गुप्ता वृषभाक्षो वृषप्रिय अनिर्वर्ते निमित्तात्मा सच्छदात्मा समक्षव श्रीवत्सवा श्रीवास श्रीपदे श्रीपताम्बरम श्रीधर श्रीश श्रीनिवास श्रीनिधे श्री विभाजन श्रीधर श्रीकर श्रीधर श्रीमाल्यो त्रयाश्रय स्वच्छ स्वंग सदानंदो नंदिर ज्योतिर्गणेश्वर विजेतात्मा विधेयात्मा सत्कीर्ति छन्न संशय उदीर्ण सर्वतः चूर्णी स सापस्त्र भूषयो भूसर्व भूतैर् विशोक शोकनाशनम अनिर्बंधो कुंभोह विद्युतात्मा विश्वसन अनिर् प्रदुग्नो विद्विक्रम कालनेमि महावीर सौर्य सौर्यजनेश्वर त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरि कामदेव कामपाल काने कान्तनुदागम अनिद्यस्य विष्णु रुद्रः धनञ्जय ब्रह्मण्यो ब्रह्मदा ब्रह्मा ब्रह्मा ब्रह्मनिवर्धन ब्रह्मदे ब्रह्म ब्रह्मो ब्राह्मे ब्रह्माज्ञो ब्रह्मण प्रिय महाकर्मो महाकर्म महातेज महार्घ महाकर्तुर महायज्ञ महायज्ञो महार्हवे सभ्या स्वप्रद प्रिय स्त्रुवं सुस्ति स्त्रुवाणर्मय पूर्णा पूरयिता पुण्यं पुण्यकीर्ति परार्धम मनोज वस्ते वस्करो वसुग्रेर वसुप्रद वसुप्रदो वासुदेव वासुसुर सुनाहवे सद्गति सद्गति सता सतां गति सत्यप्राण सुरसेन यदिश्रेष्ठ सन्निवास सुयामुन भूतभाव वासुदेव शरणं दर्पः दर्पदो दृप्तो दुर्दर्दो दुराजित विश्वमूर्ति महामूर्ति दिव्यमूर्ति महिमान अनेक मूर्ति अव्यक्त सदमूर्ति सनातन। एकोनैक सर्वगण कम यदुत्तम लोकबंधु लोकनाथो माधव भक्तवत्सल स्वर्णवर्णो हेमांगो वरांगस गंगा नदी वीरः विस्मा शून्यो घृतिशीर सलश्चलः अमानी मान्यो मानव लोक स्वामी त्रिलोकित सुमेजा मेधयो धन्य सत्यमेघ धराधरा तेजो वृषो दितिधर सर्वसिद्ध प्रकजो निगृहो व्यग्रो नेक्श्री योगदागर चतुर्मूर्तिश्चतुर्बाह चतुर्व्यूह चतुर्गति चतुरात्मा चतुर्भाव चतुर्वेद एकपाद समावीर्ता निवितात्मा दुर्जय दुरितामिच दुर्लभो दुर्गति दुर्गो दुरावासो दुराय शुभांगो लोकसारंग संतो संतुर्वर्धन इंद्रकर्म महाकर्म कृतकर्म कृतागम उद्भव सुंदर सुंदरोन्नाभ सुलोचन अधोवास अजोवास सज श्रृंगी जयंत सर्वविजयी सुवर्णबिंदु रुक्षभ्य सर्वभागीश्वरेश्वर महागदो महागतो महाबोधो महान कुमुद कुंदर कुंद पर्जन्य पावनिल अमृतासु अमृतवपु सर्वज्ञ सर्वतोमुख सुलभ स्वसृष्टिय शत्रुजित पावन न्यग्रोधो अस्वस्त्र चारुणराधसूदन शस्त्रक्ति सप्तजीभा सप्तदा सप्तवाहन अमितमूर्ति अनिर्चिन्तो भयागतनाशन अणभृष्ट कृशस्लोह गूढमन्महान अद्रिग्रह सद्वित श्वास प्रांसो बंद सर्वर्धन भारभृत कथितो योगी योगेश्वर शर्मकाम आश्रम श्रमण श्राम सुपर्णो वायुवाहन धनुर्धनो धनुर्वेदो दण्डो अपराजित सर्वस्तरो नियतांग यम सत्ववांसी सत्य सत्यधर्म परायण अभिपाय मिहागर्जो प्रियाकृति वर्धन विहाय सगतिर्ज्योति सदुर्गो रवि दर्शना सूर्य रविता रविलोचन अनंतो होत भुक्तो भुक्ता सुखदो नैगजुग्रज अणिबिंब सदामर्षि लोकाधिष्ठानामुद सनात्स नातनमुतम कपिल कपिल स्वस्ति स्वस्ति गिरि स्वस्ति स्वस्ति बोध स्वस्ति दक्षिणा और रुद्र चक्री विग्र म्यूर्दिर साधन शताब्दी सदगासीर सर्वसे सर्वेश्वरः अक्रूर पेसरो दक्षो दक्षिण सकलावर विद्युतात्मा विदधसि। पुण्यवर्षित उत्तरादशोदिष्टा पुण्योदुष्प्राप वीरः चरणः सन्तो जीवना परिवसित अनन्तरूपो अनन्तस्य यत्मूर्ति विवापः सतरो गम्भीरात्मा विदेशो विदेशो विदिवादित अनादि ध्रुवो लक्ष्मी सुराहो रुचिकामत जननो जगन्गामी गामो भीम पराक्रमः आधारनिलयो दाता पुष्पः सप्रजाकर ऊर्ध्व सत्वाचार प्राणद प्रण प्रण प्रमाणं प्राणेनेनं प्राणजीवन तत्त्वतत्त्वविदैकात्मा जन्म मृत्युराजर उर्भुव स्वतुरासाद सविता प्रतिमामहे यज्ञो यज्ञ पतिर्जर्वा यज्ञांगो यज्ञवाहन यज्ञविद्यज्ञकृतज्ञ यज्ञभोग्य साधन यज्ञान्तज्ञ यज्ञ गुम्नमान एव च आत्मयोनि स्वसंज्ञातो देवकी नंदन शिष्टा सेदसा पापनाशनं शङ्खपद्मके चक्रे सान्दव गदाधर रथा पाणसोभ्य सर्वप्रहणायुध सर्वप्रद नामहेते कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। बोले गिरिराज भगवान की जय, वृंदावन बिहारी लाल की जय, बांके बिहारी सरकार की जय। सबसे पहले प्रभु जी का यथाशक्ति दक्षिणा के साथ में इसको भगवान के ऊपर में अर्पित करना है। इसके बाद आप सब जिन्होंने तुलसी वर्षा किया है उन सबसे निवेदन है यथाशक्ति दक्षिणा के साथ में व्यासमंच के ऊपर में आकर के पोथी के ऊपर में तुलसी की वर्षा करनी है। आपको महाराज जी के हाथों से यहाँ तुलसी का प्रसादी भी दिया जाएगा। समस्त ग्रामवासी, क्षेत्रवासी, अंचलवासी, माता बहन, श्रद्धालु पर ध्यान दीजिएगा। यज्ञ परंपरा हवन प्रारंभ होने जा रही है। जो माता बहन श्रद्धालुगण हवन में सम्मिलित होना चाहते हैं उन सबसे निवेदन है अविलंब भागवत के पांडाल पर आइएगा। बंद कर दे। चलो हाँ तो इतना प्रॉब्लम। हरिओम हरिओम। हरिओम हरिओम हरिओम। प्राप्ति कामार्थे अमुक नाम महोदय से सभी अपना नाम बोले। हाँ, अमुक नाम गोत्र से अपना गोत्र बोले। हाँ बोलिए मम सकल कार्य सिद्धार्थ श्री हरिवंश पुराण श्रवण संपूर्ण पुण्य प्राप्ति निमित्त्यर्थे तुलसी वर्षा अहम करिष्ये। बोले गिरिराज भगवान की जय हो। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते, ओम नमो भगवते वासुदेवाय। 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 वासुदेवाय वासुदेवाय। वासुदेवाय वासुदेवाय। वासुदेवाय वासुदेवाय। वासुदेवाय वासुदेवाय। ओम नमो भगवते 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 वासुदेवाय। वासुदेवाय वासुदेवाय। वासुदेवाय वासुदेवाय। वासुदेवाय वासुदेवाय। वासुदेवाय वासुदेवाय। ओम नमो भगवते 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 वासुदेवाय। वासुदेवाय वासुदेवाय। वासुदेवाय वासुदेवाय। वासुदेवाय वासुदेवाय। वासुदेवाय वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। वासुदेवाय वासुदेवाय। वासुदेवाय वासुदेवाय। वासुदेवाय वासुदेवाय। वासुदेवाय वासुदेवाय। ओम नमो वासुदेवाय। वासुदेवाय वासुदेवाय। वासुदेव।